नमस्सभाये मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमसम्मान्याः अस्माकं मित्रमणयः विद्वत्प्रवराः आचार्य ललित कुमार त्रिपाठी महाभागाः तथैव सभायाः संचालकाः अन्ये च श्रोतारः विविधिषवः समेषां भवतां समिधे निर्विकल्पक विषये दार्शनिकानां कथं रीतिः वर्तते इति यथाशक्ति प्रतिविपादिशामि। यद्यपि इदं 40 सत्रं गतेषु सत्रेषु एतादृशाः बहवः दर्शनेषु ज्ञानसम्बन्धिनः विषयाः परिचर्चिताः स्युः। तथापि निर्विकल्पक विषये सैद्धान्तिक मतभेदान् ईषत् प्रस्तोतुम् इच्छामि। तत्र मन्ये आम्रेडितत्वं न स्यात् इति। विषयेऽस्मिन् साक्षात् प्रविशामि। सर्वे जानन्ति एव प्रत्यक्षं विविधं निर्विकल्पकं सविकल्पकं चेति इति। अत्र प्रत्यक्षं निर्विकल्पकं किमाकारं प्रत्यक्षं सविकल्पकं किमाकारम् इति प्रश्नः भवति। न्यायदर्शनरीत्या निर्विकल्पकम् इति नाम्नैव ज्ञायते तस्य आकारो नास्ति इति। विकल्पो नाम आकारः। आकाररहितं प्रत्यक्षं निर्विकल्पकं भवति। एवञ्च निर्विकल्पकस्य आकार प्रदर्शनं केषुचित् ग्रन्थेषु विद्यमानम् अयुक्तम् इति मन्तव्यम्। तर्हि सविकल्पकस्य आकारः कः इति पृष्टे अयं गौः, अयं दण्डी, अयं शुक्लः, अयं गच्छति, अयं डित्थः इत्याकारकं प्रत्यक्षं सविकल्पकस्य उदाहरणं भवितुमर्हति। निर्विकल्पकं नाम किम् इति लक्षणपूर्वकं कथयामः। विकल्पो नाम आकारः इति मया उक्तं। प्रकारः इत्यपि वक्तुं शक्यते। निष्प्रकारकं ज्ञानं निर्विकल्पकम्।
निष्प्रकारकं ज्ञानं निर्विकल्पकम् इत्युक्ते निर्विशेषक ज्ञानं निर्विकल्पकम् इत्यपि फलति। ज्ञानस्य हि विषयतात्रयं भवति। प्रकारता, संसर्गता, विशेष्यता इति। नाम विषये विषयता वर्तते। इयं विषयता प्रकारता रूपा, संसर्गता रूपा, विशेष्यता रूपा वा भवितुम् अर्हति। अत्र पश्यामः विषये वर्तमाना विषयता निरूपकता संबंधेन ज्ञाने वर्तते। निष्प्रकारकम् इत्यस्य निरूपकता संबंधेन प्रकारता शून्यम् अथवा प्रकारता अनिरूपकम् इति अर्थः। निर्विशेष्यकम् इत्यस्य विशेष्यता अनिरूपकम् इत्यर्थः। एवं संसर्गता अनिरूपकम् इत्यपि निर्विकल्पकस्य लक्षणं भवितुमर्हति। कः आशयः निर्विकल्पके निरूपकता संबंधेन प्रकारता विशेष्यता अथवा संसर्गता नास्ति इति यावत्। अत्र किञ्चित् उपपादनीयम्। एकस्मिन् दृष्टान्ते समन्वयः कर्तव्यः। अस्माभिरुक्तं निर्विकल्पकस्य आकारो नास्ति इति। आकारो नास्ति चेत् एतादृशं ज्ञानं निर्विकल्पकमिति उल्लेखं कर्तुं न शक्नुमः। अयं गौः इति ज्ञानं सविकल्पकम् इतिवत् एतादृशं ज्ञानं निर्विकल्पकम् इति उपपादनम् अशक्यं भवति। तर्हि प्रश्नः भवति, ज्ञानं चेत् सविषयकम् इति हि व्याप्तिः भवति निर्विकल्पकम् ज्ञानम् एव न वा? ज्ञानम् इति स्वीक्रियते चेत् तस्य निर्विकल्पकस्य सप्रकारकत्वं सविशेषकत्वं वक्तव्यमेव, अथवा ज्ञानत्वमेव न स्वीक्रियते वा इति प्रश्नः। अत्र समाधानम् उच्यते, तथा नास्ति। निर्विकल्पकस्य ज्ञानत्वं स्वीक्रियते, तथापि तस्य प्रकारता विशेष्यता संसर्गता इति विषयतात्रयं न स्वीक्रियते। तर्हि निर्विषयकस्य ज्ञानत्वं कथं भवति इति प्रश्नः। तत्र समाधानं निर्विषयकस्य ज्ञानत्वं न भवत्येव स्वीकुर्मः। तथापि
निर्विकल्पकस्य ज्ञानत्वम् उच्यते। तत्र तुरीया विषयता स्वीक्रियते। प्रकारता, विशेष्यता, संसर्गता इति विषयता त्रयं नास्ति चेदपि तुरीया काचन विषयता निर्विकल्पके स्वीक्रियते। इतः परं प्रश्नः, निर्विकल्पकं तुरीय विषयता शाली ज्ञानम् इति भवता उक्तं स्वीकुर्वन्ति, परन्तु निर्विकल्पकं प्रमा वा अप्रमा वा? प्रमायाः किं लक्षणं? तद्वति तत्प्रकारक अनुभवः प्रमा, तदभाववति तत्प्रकारकः अनुभवः अप्रमा। यस्मिन् ज्ञाने सप्रकारकत्वमेव नास्ति तत्र कथं प्रमात्वं वा भ्रमत्वं वा वक्तुं शक्यते? मास्तु प्रमात्वं भ्रमत्वं वा तत्र इति चेत् तत्र प्रश्नः भवति। यत्र यत्र ज्ञानत्वं तत्र प्रमात्व भ्रमत्व अन्यतर भवति इति काचन व्याप्तिः। एवञ्च निर्विकल्पके प्रमात्वं वा भ्रमत्वं वा वक्तव्यम् इति प्रश्नः। तत्र केचित् एवं समादधते, तथा व्याप्तिः नास्ति। निर्विकल्पकान्यज्ञानं प्रमा वा भ्रमो वा भवेत् इत्येव व्याप्तिः। एवञ्च निर्विकल्पकस्य प्रमात्वं मास्तु भ्रमत्वमपि मास्तु, कापि अनुपत्तिः नास्ति। परन्तु गदाधर भट्टाचार्य अनुसारिणः एवं ब्रुवते। प्रमात्वं नाम भ्रम भिन्न ज्ञानत्वं, भ्रम भिन्नत्वे सति ज्ञानत्वं निर्विकल्पकेपि अस्ति इति कृत्वा निर्विकल्पकं प्रमैव इति। अत्र शोधच्छात्राः अधिकतया उपविष्टाः इति भाति। अहम् अनुरुन्धे भवन्तः प्रश्नान् मध्ये मध्ये यदि कुर्युः तर्हि मम सौकर्यं भवति। यतः भ्रमभिन्नत्वम् इति लक्षणम् उच्यते चेत् निर्विकल्पकेपि प्रमात्वम् आयाति इति मया सामान्यतः उक्तं। कथम् इति प्रश्ने सति ग्रन्थस्थ परिष्कारः वक्तव्यः स्यात्। तत्र येषां जिज्ञासा भवति तेषां कृते वक्तुं शक्यते, अन्यथा तत्र अजिज्ञासूनां काठिन्यं भवति। अतः मध्ये एतावत् जिज्ञासवः पृष्टुम् अर्हन्ति। हेत्वाभास सामान्य निरुक्तौ स्वव्यधिकरण प्रकारावच्छिन्ना या या विशेष्यता तन्निरूपकत्वं भ्रमत्वं तदनिरूपकत्वं
सर्वांशे यथार्थत्वम् इति उक्तम्। तल्लक्षणरीत्या पश्यामश्चेत् निर्विकल्पकस्य प्रमात्वम् आयाति इति स्थितिः। इदानीं निर्विकल्पकस्थले तुरीया चतुर्थी काचन विषयता वर्तते इत्युक्तम् अस्माभिः। अस्तु, विषयः कः? निर्विकल्पकस्य उदाहरणम् इदमित्थमिति वक्तुं न शक्यते, परन्तु निर्विकल्पके विषयः कः इति प्रश्नस्तु तिष्ठति। तत्र कः विषयः इति चेत् पुरतः दवि प्रत्यक्षी क्रियमाणे प्रथमो भवति निर्विकल्पकाख्य ज्ञान विशेषः। तत्र निर्विकल्पकाख्य ज्ञाने भूत्वं विषयः, गो व्यक्तिः विषयः, तयोः संसर्गः अपि विषयः इत्येव नैयायिकानां सिद्धान्तः। विशेषण विशेष्य वैशिष्ट्य अनवगाहि ज्ञानं प्रत्यक्ष रूपं निर्विकल्पकम् इति तत्त्वचिन्तामणिकारेण उक्तम्। परन्तु तत्र अयं प्रश्नः उदेति भवता भूत्वं विशेषणं गो व्यक्तिः विशेष्य तयोः सम्बन्धः समवायः इति तृतीयमपि विषयः इत्युक्तम्। परन्तु वैशिष्ट्यं नाम सम्बन्धः, सम्बन्ध अनवगाहि ज्ञानं प्रत्यक्षम् इति मणिकारेण उक्तं किल, तत् कथं सङ्गच्छते इति प्रश्नः। तत्रेदं समाधानं तस्याः पंक्तेः विशेषणनिष्ठ प्रकारता, विशेष्यनिष्ठ विशेष्यता, वैशिष्ट्यनिष्ठ संसर्गता, एतत्तृतय अनिरूपकं ज्ञानम् इत्येव अर्थः। अयम् आशयः एते सर्वेपि अंशाः निर्विकल्पके भासन्ते, तथापि तत्तत् विषयनिष्ठ विषयता निरूपकत्वं संतव्यं। तत्तत् विषयनिष्ठ प्रकारता, विशेष्यता, संसर्गता रूप विषयता निरूपकत्वं निर्विकल्पके न स्वीक्रियते इति तात्पर्यम्। अयं प्रश्नः भवेत्, भूत्वं विषयः भवति, गौः विषयः भवति, सम्बन्धोऽपि विषयः भवति, तन्निष्ठ विषयता निरूपकत्वं नास्ति इत्यस्य कोऽर्थः? तन्निष्ठ
प्रकारतादि विषयता निरूपकत्वं नास्ति इत्यर्थः। तन्निष्ठ तुरीय विषयता निरूपकत्वम् अस्तु इति। पुनः प्रश्नः भवति, एते अंशाः निर्विकल्पक विषये ईषत् सूक्ष्मः इति मम भाति, अतः एव किञ्चित् विचार्य वदामि। यतः छात्राणां शोधकार्यं कुर्वतां तत्र उपयोगः भवेदिति मम मतौ भाति। पश्यन्तु, निर्विकल्पकस्य सविषयकत्वं स्वीक्रियते, निर्विकल्पके तुरीय विषयता निरूपकत्वमपि स्वीक्रियते, परन्तु निर्विकल्पके निष्प्रकारकत्वादिकम् उच्यते। अस्य कोऽर्थः इति तत्रोच्यते, ज्ञानं तावत् विषय विशिष्टं भवति। विषय विशिष्टत्वं ज्ञानस्य स्वरूप संबंधेन, स च स्वरूप संबंधः विषय विषयी भावरूपः। तत्र गोत्वादेः प्रकारत्वादिः निर्विकल्पके नास्ति इत्यर्थः। नाम निर्विकल्पकं वस्तुतः गोत्व प्रकारता निरूपकं नास्ति। सरल भाषया निर्विकल्पकं वस्तुतः गोत्व प्रकारकं न भवति, वस्तुतः गोविशेष्यकं न भवति इत्येव अर्थः। केचन निर्विकल्पके गोत्वं प्रकारतया न भाति, गोत्वं गौः विशेष्यतया न भाति इति विवरणं कुर्वते, तदा युक्तम्। अयं गौः इति ज्ञानेपि गोत्वं प्रकारतया न भाति, न हि अयं गौः इति ज्ञानं गोत्वं प्रकार इति उल्लिखति, गोत्वम् उल्लिखति तावदेव। प्रकृतम् अनुसरामः। निर्विकल्पकं नाम प्रकारता अनिरूपकं, विशेष्यता अनिरूपकं, संसर्गता अनिरूपकम् इति अस्माभिः निरूपितम्। अत्र पुनः कश्चन प्रश्नः, निर्विकल्पकं निष्प्रकारकम् इति भवता उच्यते, तर्हि निर्विकल्पकम् अस्ति तत्र किं प्रमाणम्? सविकल्पकम् अस्ति तत्र किं प्रमाणम्? अहं घटं जानामि इति प्रतीतिरेव प्रमाणम्। अहं घटं जानामि इति प्रतीतिरेव, सविकल्पकम् अस्ति तत्र प्रमाणम्। कथम्? अहं घटं जानामि, घटत्व विशिष्ट घट विषयक ज्ञानवान् अहम् इत्यर्थः। तत्र घटत्व विशिष्ट घट विषयक ज्ञानवत्वेन अहम् अर्थः आत्मा प्रकाशते। अस्मिन् अनुव्यवसाये घटत्व विशिष्ट घट विषयक ज्ञानं विषयः, घटत्व विशिष्ट घट विषयक ज्ञानं नाम घटत्व प्रकारक घट विशेषक ज्ञानम्। एवञ्च सविकल्पकम् अनुव्यवसाये विषयः भवति इति कृत्वा
अनुव्यवसायाख्येन ज्ञानेन सविकल्पकं सिद्धं न तथा निर्विकल्पकं सिद्धं भवति। कुतः घटमहं जानामीति ज्ञाने घटत्व प्रकारक ज्ञानं विषयः, घटत्व प्रकारक ज्ञानमेव सविकल्पकम्। अतः सविकल्पकं येष्टव्यं वर्तते। कस्मिन् ज्ञाने निर्विकल्पकं विषयः? निष्प्रकारक ज्ञानं हि कस्यचित् ज्ञानस्य विषयः न भवति। तर्हि निर्विकल्पकम् अस्ति तत्र किं प्रमाणम् इति प्रश्नः। तत्र समादधति गौरिति विशिष्ट ज्ञानं विशेषण ज्ञानजन्यं विशिष्ट ज्ञानत्वात् दण्डी पुरुष इति विशिष्ट ज्ञानवत् इति अनुमानमेव अत्र प्रमाणम्। निर्विकल्पकस्य निष्प्रकारक ज्ञानत्वात् तत्र निर्विकल्पकं ज्ञानं वर्तते इत्यंशे प्रत्यक्षं प्रमाणं न भवति, अनुमानमेव प्रमाणं भवेत्। अयं दण्डी इति विशिष्ट ज्ञानं यथा वा दण्ड इति विशेषण ज्ञानपूर्वकं तथैव अयं गौरिति विशिष्ट ज्ञानं भूत्वरूप विशेषण ज्ञानपूर्वकम् इति सिद्ध्यति। अत्र अयं प्रश्नः भवता निर्विकल्पके गोत्वं विषयः, गो व्यक्तिः विषयः, एवं संबंधोऽपि विषयः इत्युक्तम्। परन्तु इदानीं गोत्वं विषयः इत्युच्यते कथम् इति चेत् गोत्वं विषयः, संबंधोऽपि विषयः, गौरपि विशेष्य। पुनः वदामि, गोत्वं विषयः, संबन्धः विषयः, गौरपि विषयः इति तु सत्यं। सत्यं तथापि गोत्वं विषयः किल। एवञ्च इदं निर्विकल्पकज्ञानं गोत्वरूपविशेषणविषयकम् इति तादृशविशेषणज्ञानेन विशिष्टज्ञानं जन्यते इति कृत्वा विशेषणज्ञान रूपत्वेन प्रकृते निर्विकल्पकज्ञानं स्वीकर्तव्यम् इति आशयः। अत्र गौरिति विशिष्टज्ञानं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वात् इति यदुक्तं तत्र कश्चन प्रश्नः भवति। विशिष्टज्ञानत्वात् इत्युक्तं किल। विशिष्टज्ञानत्वं नाम विशिष्टविषयकज्ञानत्वं। विशिष्टविषयकज्ञानत्वम् इत्यत्र विशिष्टविषयकत्वं ज्ञानत्वम् इति अंशद्वयं भवति। एवञ्च ज्ञानत्वम् इत्येव हेतुरस्तु विशिष्टविषयकत्वे सति ज्ञानत्वम् इति किमर्थं वक्तव्यम् इति प्रश्नः अत्र अवतरति। अस्य
समाधानम् एवं वक्तव्यम्। गौरिति विशिष्टज्ञानं विशेषणज्ञानजन्यं ज्ञानत्वादिति उच्यते। ज्ञानत्वादि इत्युक्तौ ज्ञानत्वरूपहेतुः निर्विकल्पके अस्ति। तत्र विशिष्टज्ञान तत्र विशेषणज्ञानजन्यत्वरूप साध्यं नास्ति। साध्यं नास्ति, हेतुरस्ति, अतः व्यभिचारः। साध्यं नास्ति, हेतुरस्ति, अतो व्यभिचारः इति वक्तव्यम्। परन्तु प्रश्नः कः? सिद्ध्यसि प्रश्नः कः? निर्विकल्पक साधनार्थमिदम् अनुमानं भवति। तत्र विशिष्टविषयकत्वरूप हेतुविशेषणं किमर्थम् इति प्रश्नः। तत्र दोषः उच्यते सिद्ध्यसिद्धिभ्यां व्याघातः इति। कथं सिद्ध्यसिद्धिभ्यां व्याघातः इति चेत् निर्विकल्पकं यदि सिद्धं तर्हि इदम् अनुमानं नापेक्षितम्। निर्विकल्पकं यदि असिद्धं तर्हि ज्ञानत्वात् इत्येव हेतुरस्तु। निर्विकल्पके व्यभिचारः भवति किल, तत्र समाधानं भवति। निर्विकल्पकस्य असिद्धत्वादेव तत्र न व्यभिचारः इति। एवं च सति विशिष्टज्ञानत्वात् इत्यत्र विशिष्टविषयकत्वं यत् घटकीभूतं वर्तते तत् व्यर्थम् इति प्रश्नः। अत्र समाधानं किम् इति चेत् गौरिति विशिष्टज्ञानं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वात् इत्येव अनुमानम् अत्र विवक्षितम्। तत्र विशिष्टेति अनुपादाने किं भविष्यति? ज्ञानत्वात् इति भविष्यति। ज्ञानत्वं यदि विशेषण ज्ञानपूर्वकत्व रूप साध्यं प्रति व्याप्यं स्यात् तदा ज्ञानत्वस्य व्यभिचारित्वम् इति दोषः भवेत्। अयम् आशयः ज्ञानत्वं पुनः वदामि। ज्ञानत्वं यदि विशेषणपूर्वकत्व पुनः वदामि, क्षन्तव्यम्। गौरिति विशिष्टज्ञानं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वादित्यत्र विशिष्टेति अनुपादाने ज्ञानत्वमिति भविष्यति। तर्हि विशिष्टेत्यनुपादाने निर्विकल्पके व्यभिचारः इति वक्तव्यम्। निर्विकल्पकं सिद्धं चेत् अनुमानं व्यर्थं, निर्विकल्पकं न सिद्धं चेत् तत्र व्यभिचारः न भविष्यति इति प्रश्नः। समाधानम् उच्यते ज्ञानत्वं तावत् केवलं हेतुः भवितुं नार्हति। तथा सति अनवस्था भवति। कथम अनवस्था? ज्ञानत्वात् विशिष्टज्ञानं विशेषणज्ञानपूर्वकम् इति साध्यते चेत् तदपि विशेषणज्ञानं ज्ञानत्वेन हेतुना विशेषणज्ञानान्तरपूर्वकं स्यात्। एवमेव तदपि विशेषणज्ञानान्तरं विशेषणज्ञानान्तरपूर्वकं स्यात्। एवञ्च सति अनवस्था भवति
इति अनवस्था इति कश्चन तर्कः तर्कविधया अस्य दलस्य सार्थक्यं वक्तव्यम् अयं विषयः नूतनः कस्मिंश्चित् ग्रन्थे न्यायग्रन्थेन अन्यत्र ग्रन्थे दृष्टः नैयायिकैः तत्र शोधनीयमिदम् विशिष्टज्ञानं विशेषणज्ञानपूर्वकं विशिष्टज्ञानत्वात् इति तु लोके सिद्धं तत्र अनुपत्ति कापि वक्तुं न शक्यते एवञ्च निर्विकल्पकम् अनुमानेन सिद्ध्यति इति नैयायिकाः अहं नैयायिकमतं समाप्य अन्येषां मतानि वदामि अत्र अन्योपि विषयः वक्तव्यः वर्तते निर्विकल्पकम् इति शब्दः वर्तते निर्विकल्पकं तु सर्वं ज्ञानं भवितुमर्हति इति मणिकाराः वदन्ति चिन्तामणिकाराः पश्यन्तु अयं गौः इति ज्ञानम् इदं सविकल्पकं सप्रकारकं ज्ञानं सविकल्पकम् अयं गौः इति ज्ञानं सप्रकारकं सविकल्पकं स्वीकुर्मः परन्तु इदं ज्ञानं निर्विकल्पकमपि भवति कथम् इदं ज्ञानं व्यक्त्यंशे ऊर्ध्वप्रकारकं भवति इति सङ्कल्पः इदमेव ज्ञानं ऊर्ध्वांशे इदमेव ज्ञानं ऊर्ध्वांशे निर्विकल्पकं न हि गोत्वं किञ्चित् प्रकारेण भाति इदमेव ज्ञानं गोत्वांशे निष्प्रकारकमिति कृत्वा निर्विकल्पकं व्यक्त्यंशे सप्रकारकम् इति चिन्तामणिकाराः वदन्ति निर्विकल्पकप्रकरणे अत्र एतावत् निर्विकल्पकविषये नवीननैयायिकमतं मया उक्तं प्राचीननैयायिकमतम् इदानीम् उच्यते प्राचीनाः नैयायिकाः वाचस्पतिमिश्रादयः निर्विकल्पके जातिमात्रं विषयः इति वदन्ति न ते निर्विकल्पके जातिः व्यक्तिः संसर्गः इति तृतीयं विषयः इति अभिप्रयन्ति केवल घटत्वमात्र विषयकं ज्ञानं निर्विकल्पकम् इति तेषाम् आशयः परन्तु नवीननैयायिकाः इदं नाङ्गीकुर्वन्ति तेषाम् आशयः इन्द्रियसन्निकर्षः यदि घटत्वे इव घटेपि भवति तर्हि घटत्वमात्रं प्रथमतः प्रत्यक्षे भासते इति कथनम् अयुक्तम् इन्द्रियसन्निकर्षस्य अविशिष्टत्वात् अतः तृतीयं निर्विकल्पके विषयः तृतीयं निर्विकल्पके विषयः इति नवीनाः नैयायिकाः आशेरते मतद्वयेपि समान विषयः कः इति चेत्
विशेषण ज्ञान विधया निर्विकल्पकं कारणम् इति। इतः परं मीमांसकानां मतं किञ्चित् उच्यते। भवन्तो जानन्त्येव मीमांसकाः भट्टाः प्राभाकराः इति प्रसिद्धाः वर्तन्ते। यद्यपि मुरारिमिश्रमतमपि वर्तते, तत् तथा प्रसिद्धं नास्ति। तत्र भट्टानां मतं किमिति किञ्चित् उपपादनीयं वर्तते। ततः प्राक् प्रभाकरगुरोः मतं किमिति ईषद् विव्रियते। प्रभाकर मतानुयायिनः प्रकरणपञ्चिकायां निर्विकल्पकं घटत्व घट संसर्ग विषयकं ज्ञानम् इति स्वीकुर्वन्ति, परन्तु ते नैयायिकवत् तुरीय विषयतां नाभ्युपगच्छन्ति। तर्हि प्राभाकर मते निर्विकल्पकं किम् इति प्रश्ने तत्र अनुवृत्तत्वांशः न भासते इति स्वीक्रियते। कोऽयम् अभिप्रायः? कश्चन पुरुषः प्रथमतः एव अक्षपातानन्तरं कञ्चन विषयं प्रत्येति। स च प्रत्ययः घटत्वं व्यक्तिं तयोः सम्बन्धं च विषयीकरोति, परन्तु घटव्यक्तौ विद्यमानं घटत्वं यदा अयं गृह्णाति तदानीम् अनुवृत्तत्वेन न गृह्णाति। किं नाम अनुवृत्तत्वं? पूर्वव्यक्तिवृत्तित्वे सति एतद् व्यक्तिवृत्तित्वम्। एवञ्च प्रथमवारं यदा पश्यति तदानीम् इदं घटत्वम् अनुवृत्तं घटान्तरेपि अस्ति इत्यादिकं तेन न परामृष्टं वर्तते। अतः एतादृशं प्रथमाक्षसन्निपातानन्तरं जायमानं ज्ञानं प्राभाकरमते निर्विकल्पकप्रत्यक्षमिति मन्तव्यम्। भाट्टास्तु इदं मतं नाद्रियन्ते, ते तावत् नवीन नैयायिकवदेव ब्रुवते इति भाति। तत्र वार्तिककार मिश्राः एवं वदन्ति, अस्ति ह्यालोचना ज्ञानं प्रथमं निर्विकल्पकं बालमूकादि विज्ञान सदृशं शुद्ध वस्तुजम् इति श्लोकवार्तिकम्। प्रथमतः आलोचन रूप निर्विकल्पकं जायते। बालमूकादि विज्ञान सदृशम् इत्युक्तम्।
बालमूकादि विज्ञान सदृशं शुद्ध वस्तुजम् इत्यस्य कोऽर्थः। बालस्य मूकस्य च शब्दज्ञानं नास्ति इति आशयः। कथं? लोकविदः बालाः न भवन्ति, तेषां शब्दज्ञानं नास्ति, मूकानामपि शब्दज्ञानं नास्ति, मूकस्य प्रायोपधिरत्वात् तस्य ज्ञानं यथा वा सम्मुग्धाकारं भवति तद्वत् प्रथमतः जाति गुण क्रिया द्रव्य नामभिः विवेचन रहितम् एकं ज्ञानं जायते। तस्य ज्ञानस्य किं नाम? आलोचनम् इति नाम। तत्र नैयायिकरीतिरेव तैः अङ्गीकृता। विशेषणं भासते, विशेष्यं भासते, संसर्गोऽपि भासते, परन्तु तत् ज्ञानं तन्निष्ठ प्रकारतादि विशिष्टं न भवति। वस्तुतः तत्प्रकारकं तद्विशेषकं तत्संसर्गकं न भवति इति आशयः तत्र उक्तः वार्तिककारमिश्रैः, आचार्यैः, कुमारिलभट्टपादैः। अत्र कश्चन अंशः अवधेयः वर्तते। केचन वस्तुमात्र विषयकं ज्ञानं मीमांसकमते निर्विकल्पकम् इति चिन्तयन्ति। तत्र कारणं न विशेषो न सामान्यं तदानीम् अनुभूयते तयोराधारभूता तु व्यक्तिरेवावसीयते इति अनन्तरश्लोकः एव। तत्र किम् उक्तं? न विशेषः न सामान्यं तदानीम् अनुभूयते तयोः आधारभूता तु व्यक्तिरेव अवसीयते इति अस्ति। तत्र विशेषः नाम विशेषधर्मः, सामान्यं नाम सामान्यधर्मः। एतदुभयं न अवसीयते, आधारभूता व्यक्तिरेव अवसीयते इति कथनेन किं ज्ञायते? वस्तुमात्रं तत्र अवगम्यते इति ज्ञायते। परन्तु इदं व्याख्यानम् अयुक्तम् इति न्यायरत्नाकर दृष्ट्या लभ्यते। न्यायरत्नाकर इति श्लोकवार्तिकस्य व्याख्यानं पार्थसारथि मिश्रैः विरचितम्। तत्र हि आचार्यः प्राहुः न सामान्यम् इत्यस्य अनुवृत्तत्वम् इत्यर्थः। विशेषः न विशेषः इत्यस्य न व्यावृत्तत्वम् इत्यर्थः। यदा प्रथमवारं गामयं गृह्णाति तदानीं गोत्वे गवान्तरवृत्तित्वरूप अनुवृत्तिं न गृह्णाति।
अश्वादि व्यक्त्यंतर आवृत्तित्व रूप व्यावृत्तिमपि अयं न गृह्णाति इत्येव व्याख्यानं न्यायरत्नाकरे दृश्यते। एवञ्च नैयायिकमतमेव मीमांसकैः भाट्टैः अनुसृतमिति भट्टपादश्लोकेन अवगम्यते। भट्टपादश्लोकानां प्रामाणिकं व्याख्यानं बहु वर्तते, तथापि तत्र उत्कृष्टं पार्थसारथिमिश्राणां न्यायरत्नाकरव्याख्यानं। तद्रीत्या पश्यामश्चेत् नैयायिकमतमेव अनुसृतमिति भाति। अत्र कश्चन प्रश्नः कृतः। नाम जाति गुण क्रिया द्रव्य भेदेन सविकल्पकं पंचधा भवति इति तत्र प्रत्यभिज्ञा रूपं सविकल्पकम् अपि आपादितम्। प्रत्यभिज्ञायाः नाम विकल्पनायामेव अंतर्भावः इति तत्र निर्णयः कृतः। अस्तु, एवञ्च षष्ठी कल्पना नास्ति इति तत्र निर्णीतमस्ति। न केवलं तत्, वेदान्तिनाम् अद्वैतिनां मतं विस्तरेण ते खण्डयन्ति भट्टाः। सन्मात्र विषयकं ज्ञानं प्रत्यक्षम् इति अद्वैत दर्शनम्। तेषामयम् आशयः ज्ञानं तु क्षणमात्रं वर्तते। सत् तद्गत भेदः इति विषयद्वयं ग्राह्यं चेत् भेदस्य ग्रहणार्थं पूर्वम् अनियोगिनः प्रतियोगिनः ज्ञानमपेक्षितं। प्रथम क्षणे प्रत्यक्षं सत् विषयीकरोति चेत् तद् अनियोगिक भेदः अनन्तरं ग्राह्यः। तावत् पर्यन्तम् इदं ज्ञानं न तिष्ठति। विरम्य व्यापार अयोगात् इति कश्चन न्यायः। शब्दो वा ज्ञानं वा एकं कार्यं करोति चेत् अन्यत् कार्यमपि न करोति। अतः अयं भेदः भ्रान्तिकल्पितः। भेदस्य व्यवहारः भ्रान्ति प्रयुक्तः इति अद्वैतीनां वेदान्तीनां सिद्धान्तम् अनुद्य ते वदन्ति। तथा नास्ति। तत्र सन्मात्र विषयकं प्रत्यक्षं निर्विकल्पकं जात्यादि भेद विशिष्ट वस्तु विषयकं ज्ञानं भ्रान्तिः इति तु नास्ति। लोके अयं गौः दण्डी अयं दिग्धोऽयम् इति सप्रकारक बुद्धेः अनुभूयमानत्वात् इति रीत्या तत्र विस्तरेण पार्थसारथिमिश्रैः भाट्टमतम् अनुदितम्। अन्यत् एकं मतमस्ति, वैयाकरणानां मतं। वैयाकरणाः निर्विकल्पकं नाङ्गीकुर्वन्त्येव। न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते
अनुमिद्धमिव ज्ञानं सर्वं शब्देन भासते इति महात्मना हरिणा भणितं वर्तते। शब्दानुवेद शून्यं किमपि ज्ञानं नास्ति, अतः सर्वं ज्ञानं सप्रकारकमेव इति तेषाम् आशयः। तत्र तेषाम् आशयं भाट्टाः अनुवदन्ति, अनूद्य ते तु निराकुर्वन्ति। एवमेव अनुभवः एवं वर्तते। प्रथमतः सम्बुद्धाकारं ज्ञानं जायते इति। अहं तु तत्तन्मतानि वदामि, तत्तन्मते एकेपि प्रष्टव्याः अंशाः सन्ति चेत् भवन्तः इदानीं वा अनन्तरं वा पृच्छन्तु। अनुभवविरोधात् सर्वं ज्ञानं शब्दानुवेदयुक्तमेव इति वक्तुं न शक्यते। कश्चन श्लोकः वर्तते, अन्यथैव अग्निसंयोगात् दाहं दग्धो हि मन्यते, अन्यथा दाहशब्देन दाह अर्थः संप्रकाशते इति। अयं श्लोकः बौद्धानां श्लोकः। अहं तत्र आगच्छामि। प्रथमतः इदानीं वैयाकरणमतम् अनुभवविरुद्धम् इति भाट्टाः मन्वते। बौद्धानां मतं किम् अस्ति प्रसङ्गात् तदपि वदामि। बौद्धाः भवन्तः जानन्ति स्वलक्षणवादिनः। तेषां मते स्वलक्षणं तत्र एव प्रत्यक्षविषयः इति स्वीक्रियते। स्वलक्षणम् इत्यस्य कोऽर्थः? स्वेन व्यावर्त्यते इति स्वलक्षणं, लक्ष्यते अनेन इति लक्षणं। स्वमेव लक्षणं यस्य लक्ष्यते अनेन इति लक्षणं। तत्र ल्युट् प्रत्ययः भवति करणार्थे। लक्ष्यते नाम निश्चीयते इत्यर्थः। नाम स्वरूपमेव स्वलक्षणशब्देन उच्यते। तदपेक्षया अन्यत् किञ्चित् नास्ति इति तेषाम् अभिप्रायः। वस्तुतः स्वलक्षणमेव सत्यम्। तर्हि स्वलक्षणविषयकं ज्ञानं निर्विकल्पकं, तदेव प्रमा। विकल्पाः सविकल्पकशब्देन अभिधीयमानाः सर्वेपि भ्रमरूपाः भवन्ति। तत्र अयं श्लोकः तैः पठितः। अन्यथैव अग्निसंयोगात् दाहं दग्धो हि मन्यते, अन्यथा दाहशब्देन दाह अर्थः सम्प्रकाशते। कोऽर्थः अस्य श्लोकस्य? पश्यन्तु, निर्विकल्पकमपि प्रमाणं सविकल्पकमपि प्रमाणम् इति कथं वक्तुं शक्यते? सविकल्पकं प्रमाणं चेत् शाब्दबोधोऽपि प्रमाणं स्यात्, सविकल्पकमपि प्रमाणं चेत् शाब्दबोधः प्रमाणं स्यात्। परन्तु कथं प्रमाणं स्यात्? पश्यतु, लोके कश्चन स्पृष्ट्वा अग्निम् अनुभवति, अन्यः ऊक्त्वा अग्निम् अनुभवति। उभयोः एकाकाराधीः भवति वा? अग्निः इति उच्यमाने श्रूयमाणे यो बोधः भवति, अग्नेः हस्तेन स्पर्शे यो बोधः भवति, उभयम् एकरूपं न भवति किल? अतः प्रत्यक्षं प्रमाणम् इदं तु अप्रमाणम् इति तैः उक्तम्। तत्र अस्तु, प्रत्यक्षं प्रमाणं सविकल्पकप्रत्यक्षं प्रमाणं भवतु इति चेत् ते वदन्ति सविकल्पकप्रमाणं सविकल्पकं तु प्रत्यक्षं न भवति। कुतः? कल्पनापौढम् अभ्रान्तम् इति तेषां वाक्यं वर्तते। कल्पनापौढम् अभ्रान्तं प्रत्यक्षं निर्विकल्पकम्
विकल्पो वस्तु निर्भासात् असंवादात् उपप्लवः इति। पश्यतु विकल्पः किमर्थं तत्र न स्वीक्रियते चेत् वस्तुस्वरूपविषयकं निर्विकल्पकं वस्तुस्वरूपविषयकं निर्विकल्पकं किं भवति भ्रान्तं भवति। कल्पनापोढं कल्पनातः दूरे वर्तते इत्यर्थः। कल्पनापोढं कल्पनापोहविशिष्टम् इत्यर्थः। विकल्पस्तु कुतः न स्वीक्रियते इति चेत् असंवादः वर्तते इति। पश्यतु कश्चन एकमेव वस्तु भिन्न भिन्न रूपेण प्रत्येति। तत्र एकः श्लोकः प्रसिद्धश्लोकः उच्यते। तत्र काचन स्त्री युवती मृता, तस्याः शवं दृष्ट्वा तत्र सन्यासिनः शुनः नाम शुनकस्य तथा कामिनः भिन्न भिन्नाकारा बुद्धिः जायते। तत्सर्वमपि ज्ञानं सविकल्पकं दर्शनरूपं भवति। अनेन किं ज्ञायते? संवादः नास्ति इति। कश्चन श्लोकः वर्तते, अयं श्लोकः मुख्यः। भेदोऽयं भिन्न धर्मे प्रतिभट विषय ज्ञानज ज्ञानवेद्यः धर्म्यादेर्भेद सिद्धिः पुनरपि च तथेत्यापतेच्चानवस्था भेदे धर्म्यादि अभेदे बत भवति मृषा भेद बुद्धिः विभेदे प्रादुष्यो पूर्वदोषः न च गतिरपरा तेन भेदो मृषैव इति। भेदः न स्वीकर्तव्यः। भेदः विकल्पः। विकल्पो नाम विविधकल्पः विकल्पः। एवञ्च स्वलक्षणमेव सत्यं तद्विषयकं ज्ञानमेव प्रमा इति बौद्धानाम् आशयः। इदमपि भाट्टैः खण्ड्यते। अनुभवविरुद्धम् इदं। यदि स्वलक्षणविषयकमेव ज्ञानं प्रमा तर्हि लोके व्यवहाराः सर्वेपि बाधिताः स्युः। पश्यन्तु, इदं रजतम् इति ज्ञानं भवति, तत्र स्वलक्षणम् एव विषयः चेत् तर्हि नेदं रजतम् इति ज्ञानेपि स्वलक्षणमेव विषयः, तर्हि अस्य ज्ञानस्य तज्ज्ञानं बाधकम्, तज्ज्ञानस्य इदं ज्ञानं बाधकमिति बाध्यबाधकभावः कथं भवति? अयं बाध्यबाधकभावः उपपादनीयश्चेत् ज्ञानानां सप्रकारकत्वं स्वीकर्तव्यमेव। तर्हि सप्रकारकत्वमेव भवतु, निष्प्रकारकत्वं मास्तु इति चेत् तत्र निष्प्रकारकत्वं स्वीकर्तव्यमेव। अनुभवानुरोधात् प्रथमतः सम्मुग्धाकारं हि ज्ञानं जायते। समयः गच्छति। इतोपि सांख्यमतं वदामि। सांख्याः अपि निर्विकल्पकं स्वीकुर्वन्ति। आलोचनं व्यापार इन्द्रियाणां विकल्पस्तु मनसः इति सांख्यमतम्। इन्द्रियैः आलोचनात्मकं ज्ञानं जायते। सविकल्पात्मकं ज्ञानं मनसो व्यापारः इति सांख्यानां मतम्। अद्वैतिनां मतम् उक्तं मया। अद्वैतिनः निर्विकल्पकं स्वीकुर्वन्ति। निष्प्रकारकं ज्ञानं सन्मात्रविषयकं ज्ञानं स्वीकुर्वन्ति, परन्तु अद्वैतिनः अपि व्यवहारे निष्प्रकारकं ज्ञानं न स्वीकुर्वन्ति। निर्विकल्पकसमाधिः इत्युच्यते अथवा अखण्डाकारवृत्तिः इत्युच्यते। तत्र तावत् निर्विकल्पकत्वं भवितुमर्हति। लोके तु स्वप्रकारकमेव ज्ञानं सर्वमित्येषाम् आशयः। विशिष्टाद्वैतिनः निष्प्रकारकं ज्ञानं न स्वीकुर्वन्ति। ते तावत् प्रथमतः अयं गौः इति बुद्धिः या जायमाना सा निर्विकल्पकमिति कथ्यते। द्वितीयादि पिण्डग्रहणे
गोत्वे अनुवृत्तत्वमपि भासते। अनुवृत्तत्वं नाम किमिति पूर्वमेव मया उक्तं। पूर्वव्यक्तिवृत्तित्वे सति एतद्व्यक्तिवृत्तित्वमिति। तदानीं किं भवति? तस्मिन्नेव गोत्वे पूर्वव्यक्तिवृत्तित्व विशिष्ट एतद्व्यक्तिवृत्तित्वं ज्ञायते। अयमपि गौः इति आकारः भवति। तदेव ज्ञानं सविकल्पकमित्युच्यते। संस्कार निरपेक्ष इंद्रियजन्यं ज्ञानं निर्विकल्पकं, संस्कार सचिव इंद्रियजन्य ज्ञानं सविकल्पकम् इति भेदः तैः प्रदर्शितः। तत्र तत्र विचारः तैः कृतः। तत्र नैयायिकानाम् अनुमानं यदस्ति तदनुमानं तैः खण्डितम् अस्ति। किम् अनुमानं? विशिष्टज्ञानं विशेषणज्ञानपूर्वकं विशिष्ट गौरिति विशिष्टज्ञानं विशेषणज्ञानपूर्वकं विशिष्टज्ञानत्वात् दण्डी पुरुष इति विशिष्टज्ञानवति इति यद् अनुमानं तत्र नैयायिकैः उक्तं, तत्र तैः उपाधिदोषः उक्तः। भिन्नेन्द्रिय तत्र तैः उक्तमस्ति भिन्न इंद्रिय वेद्य विशेषणकत्वम् उपाधिः इति तैरुक्तम्। तत्र अयम् आशयः तैरुक्तः। पश्यन्तु, विशिष्टज्ञानं विशेषणज्ञानपूर्वकम् इति नियम एव नास्ति। अयं नियमः कुत्र भवति? सुरभिचन्दनम् इत्यत्र भवति। सुरभिचन्दनम् इति ज्ञानं सुरभिचन्दनम् इति ज्ञानं ज्ञानलक्षणा प्रत्यासत्या भवति। तत्र सौरभांशे ज्ञानलक्षणा प्रत्यासक्तिः, विशेष्यांशे चन्दनांशे साक्षात् इंद्रिय सन्निकर्षः, लौकिक सन्निकर्षः। तत्र सामग्री भेदः वर्तते। तादृशस्थले विशिष्टज्ञानस्य विशेषज्ञानपूर्वकत्वं भवतु यत्र इंद्रिय ऐक्यं वर्तते। अयं दण्डी इत्यादि प्रत्यक्षे तत्र विशिष्टज्ञानस्य विशेषज्ञानपूर्वकत्वनियमः नास्ति इति ते लिखन्ति। विशिष्टाद्वैतिनः तत्र न्यायपरिशुद्धिग्रन्थे लिखन्ति। अनन्तरं माध्वसिद्धान्तः वर्तते। मध्वाचार्यसिद्धान्ते तेपि सर्वं ज्ञानं सप्रकारकम् इत्येव आशयरते। तेषां पक्षेपि निष्प्रकारकं ज्ञानं किमपि नास्ति। तत्र विशिष्टाद्वैतिनां विषये एकः विषयः मया त्यक्तः। यदि भवान् सप्रकारकं सर्वं ज्ञानमिति ब्रवीति तर्हि निर्विकल्पकमिति शब्दः प्रथमज्ञाने कथं सम्भवति? निर्विकल्पकम् इत्यत्र निः इति वर्तते किल, तस्य तु अत्यन्ताभावः अर्थः, विकल्पशून्यत्वम् इत्यर्थः। इदं कथं सङ्गच्छते, नाम कथं सङ्गच्छति इति चेत् ते वदन्ति अल्पधनेपि पुरुषे दरिद्रव्यवहारवत् इति। कश्चन अल्पधनः, तस्य विषये दरिद्रः इति शब्दः प्रयुज्यते। दरिद्र शब्दस्य धनसामान्याभावान् इत्यर्थः तथापि प्रयुज्यते। तद्वत् अत्रापि प्रयोक्तुं शक्यते इति तेषाम् आशयः। एवं बौद्धमतम् अपि वेदान्तिनः खण्डयन्ति। वेदान्तिनः मीमांसकाश्च खण्डयन्ति इदम् अनुभवविरुद्धं वर्तते इति। बौद्धास्तु एकाम् अधिकां युक्तिं वदन्ति। मणिप्रदीपप्रभयोः मणिबुद्ध्याभिधावतोः मिथ्याज्ञानविशेषेऽपि विशेषः अर्थक्रियां प्रति इति। इदम् उदाहरणम् अवश्यम् अस्माभिः ज्ञातव्यम्।
अत्यन्तं प्राचीनकालात् इदम् उदाहरणम् अनुवर्तते। किम् उदाहरणम् इत्येत् मणिप्रदीपप्रभयोः मणिबुद्ध्या अभिधावतोः मिथ्याज्ञानविशेषेऽपि विशेषः अर्थक्रियां प्रति इति। पश्यन्तु, कश्चन जनः मणिम् इच्छति, तस्य मनसि मणिः अपेक्षितः इति सर्वदा आशा वर्तते। मणिः दृष्टः, तत्र मणिप्रभा दृष्टा, मणिः न दृष्टः, मणिप्रभा दृष्टा। झटिति गत्वा इयं प्रभा मणेः प्रभा इति गत्वा तत्र प्रविशति, मणिं लभते। दीपप्रभा कुत्रचित् लभ्यते, दृश्यते। मणेरेव इयं प्रभा इति मत्वा तत्र प्रवर्तते, न लभते फलम्। तथैव अर्थक्रियाकारित्वम् अर्थप्रयुक्तं ज्ञानप्रयुक्तं नास्ति। इदं तु स्वाभाविकं नास्ति। ज्ञानस्य अर्थक्रियाकारित्वं न स्वाभाविकम्। अर्थक्रिया नाम सफलक्रिया। अर्थक्रिया नाम सफलक्रिया। एवञ्च सफलक्रियाकारित्वम् अर्थस्वरूपगतं न ज्ञानस्य स्वाभाविकम् इति बौद्धाः उक्त्वा निर्विकल्पकस्य कस्यचित् अर्थक्रियाकारित्वं कस्यचित् न इति अर्थप्रयुक्तम् इति उपपादयन्ति। तत्सर्वं वेदान्तिभिः अद्वैतिभिः अन्यैश्च न स्वीक्रियते, खण्ड्यते। यतः अर्थप्रयुक्तम् अर्थक्रियाकारित्वम् इति तु नास्ति। ज्ञानं हि व्यवहारजनकं। ज्ञानस्य लक्षणमेव व्यवहारजनकत्वं। व्यवहार आनुगुण्य आपादनं ज्ञानत्वं। कस्यचित् पदार्थस्य व्यवहार आनुगुण्य आपादनं ज्ञानं करोति। ज्ञानम् अस्ति चेदेव कश्चित् पदार्थः व्यवहार अनुगुणः भवति, अन्यथा न भवति। एवञ्च ज्ञानस्य अयं धर्मः इति कृत्वा ज्ञानप्रयुक्तमेव अर्थक्रियाकारित्वम् इति वक्तव्यं, वस्तुस्वरूपप्रयुक्तम् इति न वक्तव्यं। तथा सति किं भवति, कदाचित् इदं वस्तु अर्थक्रियाकारी, कदाचित् अर्थक्रियाकारी न भवति इति स्यात्, तदयुक्तम् इति वेदान्तिनाम् अभिप्रायः। एवम् एतादृशरीत्या निर्विकल्पकविषये मतानि मया प्रायः सङ्गृहीतानि इति मन्ये। किमपि मतं त्यक्तं वा न्यायमतम् उक्तं, न्यायमतमेव वैशेषिकमतं। तत्र निर्विप्रमाणविषये वैशेषिकाणां पृथक् रीतिः नास्ति। भाटमीमांसकानाम् अपि नैयायिकमतवदेव भवति। तत्र ग्रन्थः भिन्नः, बालमूकादिविज्ञानसदृशम् इति उक्तमस्ति। सर्वं ज्ञानं सप्रकारकम् इति ये वदन्ति ते वदन्ति इदं बालमूकादिविज्ञानसदृशम् इति न स्वीकुर्वन्ति। बालमूकादीनां यद् विज्ञानं तत् निष्प्रकारकम् इति केन उक्तं? बालाः अपि व्यवहरन्ति किल, मूकाः अपि व्यवहरन्ति किल, तेषां ज्ञानं निष्प्रकारकं चेत् कथं व्यवहारः इति ते पृच्छन्ति। एवं तिर्यञ्च एवं तिर्यञ्चः अपि सप्रकारकज्ञानवन्तः एव। वयमपि अनुभवामः किल, गवादीनां सविधे वयं गच्छामश्चेत् तत्र अस्माकम् अनुकारं करोति गवादिः, अथवा अस्माकं तत्र प्रेरणां कदाचित् स्वीकरोति गवादिः। एतादृश व्यवहारः सर्वोपि
सप्रकारकज्ञानसाध्यः बालमूकादिविज्ञानसदृशम् इति तत्र भट्टपादैरुक्तं तु नयुक्तमिति वेदान्तिनां वैयाकरणानां च अभिप्रायः सप्रकारकमेव सर्वं ज्ञानमिति ये वदन्ति तेषाम् अभिप्रायः तेषां मतमपि अस्माभिः उक्तमस्ति वेदान्तिनां मतमपि उक्तमस्ति सांख्यानां मते विशेषः कोऽपि नास्ति तत्र इन्द्रियैः निर्विकल्पकात्मकज्ञानं जायते तद् निष्प्रकारकात्मकज्ञानं सविकल्पकात्मकज्ञानं तावत् मनसा जायते तस्यैव ज्ञानस्य अध्यवसायः इति नाम इति सांख्यमतमस्ति तदपेक्षया तत्रापि विचारः कोऽपि नास्ति योगमते अस्मिन् विषये कोऽपि विषयः अस्ति वा अहं न जानामि तेपि निर्विकल्पकसमाधि इति विषये किञ्चित् वदन्ति इति ज्ञायते अहं तु तावद् तत्र न दृष्टवान् एवं मतानि सन्ति इदानीमेव विरम्यते